क्लैव्यम् मास्मगमः पार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। హైందవి వారి ఆధ్వర్యంలో శతశ్లోక యువగీతలోని 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. అందులో భాగముగా 9వ రోజు 33వ శ్లోకం నుండి 36వ శ్లోకం వరకు సాధన చేద్దాము. ఓం శ్రీకృష్ణ ब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता तद्विद्धि प्रणिपातेन तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानम् उपदेक्षन्ति ते ज्ञानम् ज्ञानिनस्तत्त्वदर्शिनः ज्ञानिनस्तत्त्वदर्शिनः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः नहि ज्ञानेन सदृशम् नहि ज्ञानेन सदृशम् पवित्रमिह विद्यते पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति कालेनात्मनि विन्दति नहि ज्ञानेन सदृशं पवित्रमिह विद्यते नहि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति नहि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्ध कालेनात्मनि विन्दति नहि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानम् श्रद्धावाल्लभते ज्ञानम् तत्परः संयतेन्द्रियः
तत्परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति श्रद्धावाल्लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिमचिरेणाधिगच्छति श्रद्धावाल्लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिमचिरेणाधिगच्छति श्रद्धावाल्लभते ज्ञानं तत्परसंयतेन्द्रियः ज्ञानल्लब्ध्वा परां शान्तिमचिरेणाधिगच्छति ज्ञेयः स नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते ज्ञेयः स नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते ज्ञेयस्य नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते महाबाहो सुखं बन्धात् प्रमुच्यते